पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्रुकाविभ्यो जिघाघुंसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्थं चरभ्यः प्रकृन्तानां पतये नमो नमो वुष्णीषिणे गिरिचराय कुलुञ्जानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमो आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमो स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो